नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशशिरोवतु प्राणेशः प्राणनिलयाः प्राणान् रक्षतु मे हरिः। आकाशरात् सुधानादा आत्मानं मे सदावतु देवदेवोत्तमो पायाद्देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मां सदा कर्म साफल्यं न प्रयच्छतु। य एतद्वज्रकवचमवेद्यं वेङ्कटेशतुः सायं प्रातः पठेत् नित्यं मृत्युं तरति निर्भयः। सर्वदेवमयं देवं सर्वलोकैकनायकम् अशेषदुःखशान्त्यर्थं लक्ष्मीनारायणं भजे।